प्रधानमंत्री नरेंद्र मोदी केरल कर्नाटकयोः द्विदिवसीयायां यात्रायां प्रधानमंत्री अद्य कोच्चि विमानपत्तनस्य समीपे कालडी ग्रामे आदिशंकराचार्यस्य पवित्रं जन्मस्थलीं द्रक्ष्यति। प्रधानमंत्री कोच्चि मेट्रो सेवायाः तथा भारतीय रेल सेवायाः सार्ध-400 कोटि रूप्यकात्मिकाः परियोजनाः उद्घाटयिष्यति। अर्थव्यवस्थायां गतिः परिलक्ष्यते। भारतस्य वर्तमान वित्तवर्षस्य प्रथमं त्रैमासिकं जीडीपी इति सकलगृहोत्पादमानं सार्ध-13% वृद्धम्। गतवर्षे प्रथमं त्रैमासिकं सकलगृहोत्पादमानं 20% आसीत्। कृषि विकासमाने अपि सार्ध-4% वृद्धिः। सेवाक्षेत्रे अपि उत्कृष्टं प्रदर्शनम्। अद्यतः प्रारभ्य सितंबर मासान्तपर्यन्तं पोषण मासः आचरिष्यते। अस्मिन् वर्षे पंचमे राष्ट्रिय पोषण मासान्तर्गते स्त्री स्वास्थ्यं बालशिक्षा च मुख्य ध्यातव्यविषयाः सन्ति। ग्रामपञ्चायताः पोषणपञ्चायताः भवेयुः एतत् उद्देश्यमस्ति। प्रधानमन्त्रिणा मन की बात इत्यस्मिन् कार्यक्रमे कुपोषण विरुद्धाभियाने सहयोगार्थं जनाः आहूताः। बिहारस्य महासंयुतेः सर्वकार निर्माणस्य 22 दिवसेषु एव विवादेषु आपन्नेन कार्तिक कुमारेण गन्ना उद्योगमन्त्री इति पदेन त्यागपत्रं प्रदत्तम्। भाजपा दलस्य नेता सुशील मोदी अकथयत् इदानीं प्रथमः स्तोभः पतितः, अग्रे नैकानां स्तोभानां पतनं भविष्यति। संयुक्त अरब अमीरात देशस्य यात्रायां विदेशमन्त्री डॉक्टर एस जयशंकरः भारत संयुक्त अरब अमीरात देशयोः संयुक्तायोगस्य 14तमस्य उपवेशनस्य सह अध्यक्षतां निर्वक्ष्यति। संयुक्त अरब अमीरातस्य विदेशमन्त्रिणा शेख अब्दुल्ला बिन जायद अल नहयान इत्यमुना सह भारत संयुक्त अरब अमीरात देशयोः विशेष संवादेपि भागं ग्रहीष्यति। रूसदेशेन पुनरेकवारं यूरोपीय देशेभ्यः वातापूर्तिः प्रतिबन्धिता। प्रतिधानकारणेन नॉर्ड स्ट्रीम 1 इत्यतः वातापूर्तिः प्रतिबन्धिता। नैकेषु देशेषु ऊर्जायाः महत्सङ्कटः सम्भाव्यते। यूरोपीय देशेभ्यः रूसदेशः मूल्यसीमायां वृद्धिं कर्तुं शक्नोति। रूसदेशेन आरोपाः निरस्तीकृताः। एशिया क्रिकेट चषक स्पर्धायां भारतेन हांगकांग दलं 40 धावनाङ्कैः पराजित्य श्रेष्ठ 4 दलेषु स्थानं प्राप्तम्। 2 द्वन्द्वौ विजित्य प्रथमे समूहे शीर्षस्थाने भारतीयं दलम्। अपरे समूहे श्रेष्ठ 4 दलेषु स्थानप्राप्त्यर्थं श्रीलङ्का बांग्लादेश देशयोर्दलयोर्मध्ये द्वन्द्वो भविष्यति। अद्य अभिवादये, अहमस्मि दीप्ति शर्मा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। प्रधानमन्त्री नरेंद्र मोदी केरल कर्नाटक प्रदेशयोः द्विदिवसीयायां यात्रायाम् अद्य कोच्चि नगरं प्राप्स्यति। प्रधानमन्त्री अद्य सायंकाले कोचीन अन्ताराष्ट्रिय विमानपत्तनात् आदिशंकराचार्यस्य जन्मभूमिं द्रष्टुं कालडी क्षेत्रं गमिष्यति। एतदतिरिच्य प्रधानमन्त्री नरेंद्र मोदी कोच्चि मेट्रो सेवायाः तथा भारतीय रेल सेवायाः सार्ध-400 कोटि रूप्यकात्मिकानां परियोजनानाम् उद्घाटनं शिलान्यासं च करिष्यति। प्रधानमन्त्री अद्य जवाहरलाल नेहरू क्रीडाङ्गण तथा इन्फो पार्क स्थलम् अनयोः योजिकायाः 11 किलोमीटर परिमितायाः कोच्चि मेट्रो सेवायाः द्वितीयचरणस्य आधारशिलां स्थापयिष्यति। प्रधानमन्त्री मोदी कुरुम्पन्थरा कोट्टायम चिंगवनम रेल सेवायाः द्वित्वकरणं, कोल्लम पुणालूर एकल सेवायाः विद्युतीकरणम् अपि च 2 विशेष रेल सेवे पताका प्रदर्शनेन राष्ट्राय समर्पयिष्यति। सः कतिपयेषु रेल संस्थात्र पुनर्विकासस्य आधारशिलामपि स्थापयिष्यति। अस्मिन् कार्यक्रमे केरल प्रदेशस्य राज्यपालः आरिफ मोहम्मद खानः, मुख्यमंत्री पिनाराई विजयनः अपि सम्मिलितौ भविष्यतः। इतः पश्चात् प्रधानमन्त्री भाजपा इति दलस्य प्रदेशस्य मुख्य परिषदः उपवेशने सम्मिलितो भविष्यति। श्वः प्रातः 9:30 प्रधानमन्त्री सार्वजनिक क्षेत्रस्य कोचीन शिपयार्ड लिमिटेड इत्यनेन निर्मितं देशस्य प्रथमं स्वदेशी विमानवाहक विक्रान्तं नौसेनायां संयोक्ष्यति।
राष्ट्रिय पोषण मासः अद्यारभ्य सितंबर मासस्य 30 दिनाङ्कं यावत् आमानयिष्यते। महिला बाल विकास मन्त्रालयेन 5तमं पोषण मासः आमान्यते। अस्मिन् वर्षे महिलानां स्वास्थ्योपरि बालकानां च शिक्षायाः उपरि विशिष्टावधानं प्रदास्यते। ग्रामपञ्चायतानां सहभागित्वेन पोषण पञ्चायतानाम् आयोजनं करिष्यते। अपि च सशक्त नारी साक्षर बालाः स्वस्थ भारतम् इति लक्ष्यप्राप्तिः करिष्यते। अस्य मुख्योद्देश्यं वर्तते ग्रामीणक्षेत्रेषु पोषणस्य महत्त्वं जनाः जानीयुः, अपि च कुपोषणस्य दुष्प्रभावेभ्यः ते मुक्ताः भवेयुः इति। प्रधानमंत्री नरेंद्र मोदी गत मन की बात इत्याख्ये कार्यक्रमे एव अस्मिन् अभियाने जनानां सहभागितायाः कृते आह्वानं कृतवान्। तेन कथितं यत् सितंबर मासः उत्सवैः साकं पोषणनिमित्तमपि समर्पितम् अस्ति। अर्थव्यवस्थायाः विषये प्रशासनस्य मोदावहा वार्ता। देशस्य वर्तमान वित्तवर्षस्य प्रथमं त्रैमासिकं जीडीपी इति सकल गृहोत्पादस्य वृद्धिमानं 13.3% अस्ति। गत वित्तवर्षस्य समान त्रैमासिकं सकल गृहोत्पादमानं 20% आसीत्। तथ्यानुसारं वर्तमान वित्तवर्षस्य प्रथमे त्रैमासिके सकल गृहोत्पादस्य वृद्धिमानं अर्थव्यवस्थायाः दृढतां प्रदर्शयति। प्रथमे त्रैमासिके काले कृषिक्षेत्रे अपि वृद्धिः परिलक्षिता। कृषिविकासमानं 4.5% अस्ति। सेवाक्षेत्रे अपि उत्कृष्टं प्रदर्शनम् अंकितम्। येषु ट्रेड, होटल्स, ट्रांसपोर्ट एंड कम्युनिकेशन इत्यस्मिन् क्षेत्रे सर्वाधिका 25% वृद्धिः अंकिता। अनेन सहैव प्रकाशनक्षेत्रे अपरासु सेवासु च 26% अधिका वृद्धिः परिलक्षिता। गृहमन्त्री अमित शाहः अद्य नवदिल्ल्यां सीपीएफ इत्यस्य केन्द्रीय सशस्त्र आरक्षि बलस्य आवास व्यवस्थायाः अन्तर्जालीय फलकस्य शुभारम्भं करिष्यति। गृहमन्त्रालयेन कथितं यत् केन्द्रीय सशस्त्र आरक्षि बलस्य कार्मिकेभ्यः आवास संतुष्टि अनुपात वृद्धिः प्रशासनस्य प्राथमिकतासु अस्ति। मन्त्रालयेन सूचितं यत् आवंटनस्य संशोधित नीतीनां क्रियान्वयार्थं तथा आवंटन प्रक्रियायां पारदर्शिता मानेतुं आवास व्यवस्थायाः अन्तर्जालीय फलकं विकसितं कृतमस्ति। फलकमिदं केन्द्रीय सशस्त्र आरक्षि बलस्य तथा असम राइफल्स इत्यस्य पात्रकार्मिकेभ्यः आवासानाम् अन्तर्जालीय पञ्जीकरण प्रक्रियायाम् आवंटने च साहाय्यं करिष्यति। त्रिदिवसीयायां यात्रायां संयुक्त अरब अमीरातं प्राप्तः विदेशमन्त्री एस जयशंकरः स्वीय समकक्षेण शेख अब्दुल्ला बिन जायद अल नाहयान इत्यमुना सह भारत संयुक्त अरब अमीरात देशयोः संयुक्तायोगस्य 14तमयोः उपवेशनस्य तथा तृतीय रणनीतिक संवादस्य सह अध्यक्षतां निर्वक्ष्यति। अस्मिन्नुपवेशने एस जयशंकरः स्वीय समकक्षेण सह रणनीतिक सहभागितां समीक्ष्यति। विदेश मंत्रालयानुसारं भारत संयुक्त अरब अमीरात देशौ व्यापार नवीकरणयोर्जायाः तोयप्लव सुरक्षा स्वास्थ्य शिक्षा मिथ संबद्धैः सह सहभागितां दृढीकर्तुं कटिबद्धौ स्तः। विदेशमन्त्री डॉक्टर एस जयशंकरः अबुधाबी यात्रायां सहिष्णुता सह अस्तित्व मन्त्रिणा शेख नहयान बिन मुबारक अल नहयान इत्यमुना सह संवादितवान्। शेख नहयानः भारतीय समुदायस्य योगगतिविधिभ्यः क्रिकेट सांस्कृतिक सहयोगाय च दृढ समर्थनं प्रशंसितवान्। सर्वाइकल कैंसर इति महारोग विरुद्धं भारतेन प्रथमं स्वदेशीय सूच्यौषधं प्राप्तम्। सीरम इंस्टीट्यूट ऑफ इंडिया बायोटेक्नोलॉजी विभागद्वारा च अद्य देशस्य प्रथमं स्वदेशी सूच्यौषधं प्रारप्स्यते। एषः रोगः महिलासु जायमानेषु रोगेषु द्वितीयस्थाने वर्तते। प्रथमस्थाने स्तन कैंसर इति अस्ति। अनेन सूच्यौषधेन सर्वाइकल कैंसर इति रोगस्य निवारणे सुगमता भविष्यति। बिहार प्रदेशे महासंयुतेः सर्वकारस्य निर्माणानन्तरं नीतीश सर्वकारस्य मन्त्रिमण्डलस्य प्रथमं त्यागपत्रं दृष्टम्। नीतीशकुमारस्य मन्त्रिमण्डलस्य मन्त्रिणा कार्तिक कुमारेण स्वपदात् त्यागपत्रं दत्तम्।
ह्यः प्रातः एव कार्तिककुमारात् विधिविभागं प्रत्यानीय इक्षुविभागस्य मन्त्रित्वं प्रदत्तमासीत्। अनन्तरं सायं पर्यन्तं तेन त्यागपत्रं दत्तं यत् नीतीशकुमारेण स्वीकृतम् अपि च राज्यपालाय प्रेषितम्। इक्षु उद्योग विभागस्य अतिरिक्त प्रभारः राजस्व भूमि सुधार मन्त्री आलोक कुमार मेहता वर्याय प्रदत्तम् अस्ति। बिहार प्रदेशस्य भारतीय जनता पार्टी दलस्य प्रवक्त्रा अरविंद कुमार सिंहेन कथितं यत् एतादृशस्य जनस्य मन्त्रित्वेन नियुक्तिः दुर्भाग्यपूर्णा आसीत्। भारतीय जनता पार्टी के दबाव में आज बिहार सरकार में मंत्री श्री कार्तिक सिंह जी का इस्तीफा देना पड़ा। वारंटी होने के बाद भी माननीय मुख्यमंत्री जी पुलिस वेरिफिकेशन के बाद भी उन्होंने शपथ ग्रहण कराया। यह बहुत बड़ा दुर्भाग्य का विषय था। भारतीय जनता पार्टी ने जब बार बार आईना दिखाने का काम किया तो उन्होंने गिरगिट के जैसा रंग बदल करके उनका विभाग बदलने का काम किया। और भी जो बागी और दागी मंत्री हैं आपके, उनका भी इस्तीफा ले माननीय मुख्यमंत्री जी। यूक्रेन देशेन सह प्रवर्तमान संघर्ष मध्ये रूस देशेन महत्वपूर्णः निर्णयो विहितः। रूस देशेन यूरोपीय देशेभ्यः ऊर्जायाः वातस्रोतानाम् आपूर्तिः प्रतिबन्धिता। रूस देशेन पुनरेकवारं प्रमुख वातस्रोतसः नॉर्ड स्ट्रीम 1 इत्यतः यूरोपीय देशेभ्यः आपूर्तिः पूर्णरूपेण प्रतिबन्धिता कृता। रूसदेशेन कथितं यत् देशस्य निर्माण्याः प्रतिधानकारणेन नॉर्ड स्ट्रीम 1 इत्यतः आपूर्तिः आगामी मासेभ्यः बाधिता अस्ति। रूसदेशेन पूर्वतः एव 20% करमूल्ये वातस्रोतानाम् आपूर्तिः क्रियते। इतः पश्चात् यूरोपस्य नैकेषु देशेषु ऊर्जायाः महत् संकटः सम्भाव्यते। रूस यूक्रेन देशयोः युद्धस्य षडाभ्यासेभ्यः पश्चादपि विश्वस्य देशाः रूसदेशाय प्रतिबन्धनं संयोजयन्ति। अस्मिन् मध्ये यूरोपीय संघस्य सदस्यदेशैः रूसदेशेन सह 2007 वर्षस्य वीजा इति सौविध्यानुबन्धं स्थगितुं सहमतिः प्रकटिता। बुधवासरे चेक गणराज्यस्य राजधान्याम् एकस्मात् अनौपचारिकोपवेशनानन्तरं यूरोपीय संघस्य विदेश प्रकरण सुरक्षा नीतेः उच्च प्रतिनिधिः जोसेफ बोरेलः अकथयत् यत् अनुबन्धः समग्रतया निलम्बितः। CPDHE इति उच्च शिक्षा व्यावसायिक केंद्र द्वारा आयोजितस्य 14 दिवसीय अंतर्विषयक पुनश्चर्या पाठ्यक्रमस्य समापन समारोहः अगस्त मासस्य 30 दिनाङ्के आहूति दिवस रूपेण दिल्ली विश्वविद्यालये सम्पन्नः जातः। अस्याः कार्यशालायाः उद्घाटनम् आभासीय माध्यमेन राष्ट्रिय सहसंगठन मंत्री शंकरानन्दस्य, भारतीय शिक्षण मंडलस्य संपूर्णानंद संस्कृत विश्वविद्यालयस्य कुलपतेः प्रोफेसर हरेराम त्रिपाठी वर्यस्य च संयुक्त तत्त्वावधाने च विहितम् आसीत्। कार्यक्रमस्य मुख्य विषयः आसीत् संस्कृतेन संस्कृतिः इति। कार्यशालायाः मुख्योद्देश्यम् अभिवर्णयता प्रोफेसर गीता सिंह वर्यया कथितं यत् भारतीय संस्कृतेः अभिवर्धने संस्कृतस्य अतुल्यं योगदानं वर्तते। एवञ्च भौतिक तथा आध्यात्मिक विकासस्य परस्पर समन्वयेन एव भारतदेशः विश्वस्य नेतृत्वं करिष्यति। दिल्ली विश्वविद्यालयस्य कुलपतिः प्रोफेसर योगेश सिंहः उक्तवान् यत् संस्कृतं जनभाषा भवेत्, अपि च अन्य विषयैः साकं संस्कृतस्य संयोजनम् आवश्यकम्। डॉक्टर सोनल मानसिंह वर्यया स्वविशिष्ट वक्तव्ये गुरुशिष्य परंपरायाः महत्ता विषयम् अपि च कला अध्यात्म नारी सम्मान कलायाः व्यवहारिक पक्ष विषयांश्च वर्णिताः। कार्यक्रमे विशिष्ट वक्तृरूपेण आमन्त्रितेन प्रोफेसर रमेश कुमार भारद्वाज वर्येण उक्तं यत् कथं वर्तमाने प्रचलितेषु विविध विषयेषु संस्कृतम् अन्तर्निहितमस्ति इति। सम्यक् कृतं परिष्कृतम इति संस्कृतम, जो सभी बातों को सम्यक रूप से ऑर्डर में ले आवे और परिष्कृत कर दे, शुद्ध कर दे, वो संस्कृत है। संस्कारित कर दे, वो संस्कृत है। और संस्कृत इस देश की सनातन भाषा है, विश्व बंधुत्व की भाषा है। एशिया क्रिकेट चषक स्पर्धा मालिकायां भारतदेशेन हांगकांग दलं 40 धावनाङ्कैः पराजित्य श्रेष्ठ 4 दलेषु स्थानं प्राप्तम्। अफगानिस्तान देशेन अतिरिक्तं श्रेष्ठ 4 दलेषु स्थानप्राप्तेषु भारतं द्वितीयं दलम् अस्ति।
एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।